ॐ दशभुजाय हनुमतये स्वाहा। ॐ दशभुजाय स्वाहा। खगाननाय स्वाहा। ॐ कपिवक्त्राय स्वाहा। ॐ कपिपतये स्वाहा। ॐ नरसिंहाय स्वाहा। ॐ महाच्युतये स्वाहा। ॐ भीषणाय स्वाहा। ॐ भावकाय स्वाहा। ॐ वन्द्याय स्वाहा। ॐ वराहाय स्वाहा। ॐ वायुरूपदृशे स्वाहा। ॐ लक्ष्मणप्राणदात्रे स्वाहा। ॐ पराजितदशाननाय स्वाहा। ॐ पराजितानिवासिने स्वाहा। ॐ वटवे स्वाहा। ॐ वचनकोविदाय स्वाहा। ॐ सुरस्यासिविर्मुक्ताय स्वाहा। ॐ सुरस्याभिनिर्मुक्ताय स्वाहा। ॐ सिंहकाप्राहरणकाय स्वाहा। ॐ लङ्कालङ्कारविध्वंसिने ॐ किङ्कारान्तकाय ॐ जम्बमालीन हन्त्रे ॐ उग्ररूपदृशे गम्भीरनिन्दाय ॐ महारावणकुलान्तकाय ॐ कालनेमि प्राणहरिणे ॐ मकरीशापमोक्षाय ॐ रसाय ॐ रसज्ञाय ॐ सम्मानाय ॐ रूपाय ॐ चक्षुषे ॐ श्रुतये ॐ वाचसे ॐ घ्राणाय ॐ गन्धाय ॐ स्पर्शाय ॐ स्पृशाय ॐ स्पर्शनाय ॐ अहंकार गमान गमाय ॐ नेति नेति निति गम्याय वैकुंठ भजन प्रियाय ॐ गिरीशाय ॐ गिरिजान्तकाय ॐ दुर्वाससे ॐ कवल ॐ भृगवे ॐ वसिष्ठाय ॐ नारदाय ॐ तुम्बराय ॐ अमलाय ॐ विश्वक्षेत्राय ॐ विश्ववेदाय ॐ विश्वनेत्राय ॐ विश्वपाय ॐ याजकाय ॐ याजमानाय ॐ यजमानाय ॐ पावकाय ॐ पितृभ्यो ॐ श्रद्धायै ॐ बुद्ध्यै ॐ क्षमाय ॐ तन्द्रायै ॐ मन्त्राय ॐ मन्त्रयित्रे ॐ स्वराय ॐ राजेन्द्राय ॐ भूतपतये ॐ भूपतये ॐ रुण्डमालिने ॐ संसारथये ॐ नित्यसम्पूर्णकामाय ॐ भक्तकामदुहे ॐ उत्तमाय ॐ गणपाय ॐ केशवाय ॐ भ्रात्रे ॐ पित्रे ॐ मात्रे ॐ मारुतये ॐ सहस्रमूर्ध्ने ॐ अनेकास्याय ॐ सहस्राक्षाय ॐ सहस्रपदे ॐ कामजिते ॐ कामदहनाय ॐ कामाय ॐ कामफलप्रदाय ॐ मुद्रापहारिणे ॐ रक्षोघ्नाय ॐ क्षितिहाराय ॐ बलाय ॐ नखदंष्टायुधाय ॐ विष्णवे ॐ भक्तभवभयप्रदाय ॐ दर्पघ्ने ॐ दर्पदाय ॐ दंष्टासमूर्तये ॐ अष्टमूर्तये ॐ अमूर्तिमते ॐ महानिधये ॐ महाभागाय ॐ महाभर्गाय ॐ महार्दुधाय ॐ महाकाराय ॐ महायोगिने ॐ महातेजसे ॐ महाज्योतये ॐ महाशनाय ॐ महानादाय ॐ महामन्त्राय ॐ महामतये ॐ महागम। विक्रमाय स्वाहा। ॐ महोदराय स्वाहा। ॐ महादेवात्मकाय स्वाहा। ॐ विभवे स्वाहा। ॐ रौद्रकर्मणे स्वाहा। ॐ क्रूरकर्मणे स्वाहा। ॐ रत्ननाभाय स्वाहा। ॐ कृतागमाय स्वाहा। ॐ अम्भोदिलङ्घाय स्वाहा। ॐ सिंहाय स्वाहा। ॐ सत्यधर्मप्रमोदनाय स्वाहा। ॐ जितामित्राय स्वाहा। ॐ जयाय स्वाहा। ॐ सोमाय स्वाहा। ॐ विजयाय ॐ सिद्धार्थाय स्वाहा। ॐ सिद्धिदाय स्वाहा। ॐ सिद्धसङ्कल्पाय स्वाहा। ॐ सिद्धहेतुकाय स्वाहा। ॐ सप्तपादचरणाय स्वाहा। ॐ सप्तशीर्गवन्दिताय स्वाहा। ॐ सप्तबिन्दलङ्घाय स्वाहा। ॐ वीराय स्वाहा। ॐ सप्तदीपोरुण्डमण्डलाय स्वाहा। ॐ सप्तरङ्गराजसुखदाय स्वाहा। ॐ सप्तमात्रे निवेदिताय स्वाहा। ॐ सप्तस्वर्णलोकमुकुन्दाय स्वाहा। ॐ सप्तहोत्रे स्वाहा। ॐ स्वरश्रयाय स्वाहा। ॐ सप्तछन्दो निधये स्वाहा। ॐ सप्तछन्दसे स्वाहा। ॐ सप्तजनश्रयाय स्वाहा। ॐ सप्तसामोपमिताय स्वाहा। ॐ सप्तबालश्रयाय स्वाहा। ॐ मेधाय स्वाहा। ॐ कीर्तिदाय ॐ पराभिचरसमनाय ॐ सुखघ्ने स्वाहा। ॐ बन्धमोचदाय ॐ नवद्वारपूर्धाराय स्थान है। पहले देखो। ॐ धर्मनेत्रे ॐ कृपाकराय ॐ उग्रपिताय ॐ उग्रवेगयाय।